शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। मुक्तामणिस्त्वं नयनं ममेति राजेति जीवेति चिरं सुतत्वम् इत्युक्तवत्याह तव वाचि मातः ददाम्यहं तण्डुलमेव शुष्कम्। अम्बेति तातेति शिवेति तस्मिन् प्रसूतिकाले यादवो च उच्चैः कृष्णेति गोविन्द हरे मुकुन्देति अहो जनन्यै रचितोऽयम् अञ्जलि। आस्तां तावदियं प्रसूतिसमये दुर्वारशूलव्यथा नैरुच्यम् तनुशोषणं मलमयी शय्या च संवत्सरी एकस्यापि न गर्भभारभरणस्क्लेशस्य यस्या क्षमः दातुं निष्कृतिम् उनतोऽपि तनयः तस्यै जनन्यै नमः। गुरुकुलम् उपसृज्य स्वप्ने काले तु दृष्ट्वा यति समुचितवेषं प्रारुदोत्वमुच्चैः गुरुकुलम् अथ सर्वं प्रारुदत्ते समक्षं सपदि चरणयोस्ते मातरस्तु प्रणामः। न दत्तं मातस्ते मरणसमये तोयमपि वा स्वधावानो दत्ता मरणदिवसे श्राद्धविधिना न जप्त्वा मातस्ते मरणसमये तारकनामम् अनुराकाले सम्प्राप्ते मयि कुरुदयां मातुरतुलाम्।